पद्मे ततत् किं ततत् किं ततत् किं ततत् किं गुरोरष्टकं यः पठे पुण्यदेहि यतिरूपपैर्ब्रह्मचारिणगे लभते अंचितार्थं परं ब्रह्मचर्य गुरोरुक्तवाक्ये मनो यस्य लग्नम्। श्रीशंकराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशंकराचार्यवर्यं धर्मप्रचारेति दक्षं योगी गोविन्दपादाब्जसंन्यासदीक्षं दुर्वादिगर्वापनोदं पद्मपादादिशिष्यालि संसेव्यपादं श्रीशंकराचार्यवर्यं सार्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशंकराचार्यवर्यं शङ्कादिदम्बोलिलीलं किङ्कराशेषशिष्यालितन्त्रानशीलं बालार्कनिकासचेलं बोधिताशेषवेदान्तगूढार्धजालं श्रीशंकराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशंकराचार्यवर्यं रुद्राक्षमालाविभूषं चन्द्रमौळीश्वराराधनावाप्ततोषं विद्राविताशेषदोषं भद्रपूगप्रदं भक्त्यलोकस्य नित्यं श्रीशन्तं श्रीशंकराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशंकराचार्यवर्यम्। मयि वर्चोबलमोजो निधत्ता यदतः सम्प्रेतिरः मनदताहते तस्मादानद्यो नामस्तदा वो नामानि सिन्धवः यत्प्रेषिता वरुणेन ता शीबकं समवल्गता तदा आप्नोदिन्द्रो वो यदेस्तस्मादापो अपगामज्ञस्यन्दमाना अवेवरदवो हिकुम् इन्द्रो वशक्तिभिर्देभिः एको देवोऽप्यतिष्ठच्छन्दमाना यथा वशम् उदानिशर्महेवति तस्मादुदकमुच्यते आपो भद्राघ्रमिदापासुरग्ने सोमो बिभ्रत्यापरित्ताः तीव्रोरसो मधुभृतामरङ्गम आमा प्राणेन सह वर्चसागन् आदित्पश्यामि तव शृणोम्यामा घोषो गच्छति वान्न आसाम् अन्येभे जानो मृतस्य तर्हि हिरण्यवर्णादृपं यदा वः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वशिवतमो रसस्तस्य भाजे देहनः यदीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया जिन्वथा आपो जनयथा जनः दिविश्रयस्वान्तरिक्षये तस्य पृथिव्या ब्रह्मवर्चसा यत्वा अपाङ्ग्रहान् गृह्णाति। विश्वदस्य मनुष्णीयं भवावाजस्य संगते आप्यायस्वमदिन्तमसाम विश्वाभिरोतिभिः भवानस्य प्रथस्तमः सन्देवयागं समयन्तु वाजा संवृष्णीयान्यभिमादिशाः आप्यायमानोऽमृताय सोमदे विश्ववागस्युत्तमानधिष्वा सद्यो जातं प्रपद्यां सद्यो जाताय वै नमो नमः। भवे भवेनादि भवे भस्मां भवोद्भवाय नमः। ओं दधिक्रावण्णाकारं जष्णारश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणयोगं चिदार्शत आदधिक्राश्वसा पञ्चकृष्टे सूर्यैव ज्योतिषापस्तदाना सहस्रसा शतसा वाज्यर्वा भुनक्तमध्वासमिमावचागुंसि। ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमः नमः। शुक्रमस्य ज्योतिरस्य तेजोस्य देववस्सवितोत्पन्ना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः कृतं मिक्षरे कृतमस्य योनिर्कृते श्रुतो कृतमस्य धामा अनश्वधमा वहवादयस्व स्वाहा कृतं वशवक्षिहव्यम् अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वभ्यो नमस्ते सर्वद्ररूपेभ्यः
मधुवातारुतायते मधुक्षयन्ति सिन्धवः माध्वेर्न सन्तोषधेः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्योवस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः यन्मधुनो मधव्यं परममन्नाद्यं वीर्यम् तेनाहं मधुना मधव्येन परमेनान्नाद्येन वीर्येण परमोऽन्नादो मधव्योऽसानीत् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तानः शिवा शर्करा सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासु तत्सम्भरन्नुतरतो निधाय अधिप्रयच्छन्द्रुदिन्तरेयं स्वादः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वहवेतु नाम्ने स्वादुर्मित्राय वर्णाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः ईशान सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्तकुंहसः अपैतु मृत्युर्मृतन्न आगन्वैव स्वतो नो अभयं कृणोतु पर्णं वनस्पते निवाभिनश्यीयतागुं रयिस्तचदान्नश्चेपतिः परं मृत्यो अनुपरेहि पन्थायस्ते स्वैतरो देवयानात् चक्षुष्मये शृण्वते ते ब्रवीविमानः प्रजागुं रेरिषमोतवीरान् वातं प्राणं मनसान् वारभामहे प्रजापतियो भुवनस्य गोपाः तनो मृत्योस्त्रायतान् पाक्तकुंहसोज्योग्जीवाचरामशीमहि अमुत्र भूयादथयद्यमस्य बृहस्पते अभिशस्ते रमञ्चः प्रत्योहतामश्विना मृत्युमस्मात् देवानामग्नेभिजाचीभिः हरिगुंहरं तमनुयन्ति देवा विश्वस्येषानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेतमागादयनं मा विवधे विक्रमस्व शल्कैरग्निमिन्धानो भौ लोकौ सनेमहं भयोर्लोकयोरुद्ध्वाति मृत्युन्तराम्यहं माच्छिदो मृत्यो मामधेर्मा मे बलं विबृहो मा प्रमोषेः प्रजां मा मे दीर्षाय जग्रचक्षसन्त्वा हविषा विधेमा मानो महान्तमुतमानोर्भगं मानोक्षन्तमुतमानोक्षिदं मानो विधेः पितरं मोदमातरं प्रियामानस्तनवो रुद्ररीषः मानस्तोकेतने मान आयुषमानो घोषमानो अश्वेषरीर्षः वीरान्मानो रुद्रभामिदो वधेर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परितो बभूव यत्कामास्तेजहमस्तन्नोऽस्तु वेगस्यामपतोरयीणां स्वस्तिधा विशस्पतिर्वित्रः वृधो वशे विशेन्द्रः पुरोहितः स्वस्तिदा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिबन्धनां मृत्योर्मुक्षीयमामृतात् अपमृत्युमपक्षुधम् अपेतस्य पथञ्जहि अधानो अग्नावः राजस्पोषकं सहस्रिणम् एते सहस्रमयितं पाशाः मृत्योमत्याय हन्तवे तान्यज्ञस्य मायया सर्वानवेजामहे मृत्यवे स्वाहा वोद्भव स्वाहा ओजो बलम् ब्रह्मक्षत्रं यशो महत् सत्यं तपो नाम रूपममृतं चक्षुश्रोत्रं मन आयुः विश्वं यशो महः समन्तवो हरोभाः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददभ्याववित्स्व कण्ठद्वारान्दराधर्षा नित्यपुष्टाङ्गदेशिनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् अस्मै गायता नरः पौमानायेन्दवे अभिदेवां यक्षते आयनेते परायणे दूर्वा आरोहन्तु पुष्पिणेः तदाश्च पुण्डरीकानि समुद्रस्य ग्रहा इमे तत्सुवर्णगुं हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म य एवगुं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति तच्छयोरावृणीमहे गादं यज्ञाय गादं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं तन्नास्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 अस्य रुद्रस्य भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवतो तैषवे नमः नमस्ते धन्वने बाहुभ्यामुदते नमः या तैष शिवतमा शिवं बभूवते धनुः शिवा शरव्या यादवतया नोर्द्रमडया यादो रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिषाकशीः यामिषं गिरिशन्तः स्तोभिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुरमाहिगुं सयः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि
स्थानः सर्वमित्यकदयक्ष्मकं सुमनासत् अध्यवोचति प्रथमो दैव्योऽभ्यग अहेगश्च सर्वाण्यं भयं सर्वाश्च यातु धान्यः असो यस्ताम्रोणुदपस्तु मङ्गलः एतैमागं रुद्रापुतो दिक्षुश्रुता सहस्रशो वैशाखं हेडयीमहे असव्योमसर्पति नीलग्रीवो विलोहितः उतैनं गोपादुषन्नुदहार्यः उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेघवे अथो ये सत्त्वानो हन्तेभ्यो नमः प्रपञ्चधन्वनस्तु भयोरात्मयोज्याम् याश्च हस्तैषवः पराता भगवोपा अवदत्त धनस्तकं सहस्राक्षिषदे शुधे शैरशल्याणं मुखाशवो न समना भवा विद्युन्धनः कबर्दिनो शल्यो बाणवागुमुता अनेशन्नस्येषबाभुरस्य निषङ्गधेः यादेहे तर्मे दुष्टमहस्ते बभूवते धनुः तया अस्मान् विश्वस्तु मे क्ष्मया परिभ्रया नमस्ते अस्त्वायुधाय नातुता धृष्णवे उपाभ्यां हृदे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतु अस्मान् वनक्तु विश्वदः अथो येषुस्तवारे अस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येषाङ्गपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो भवस्य हेत्यै च गदां पतये नमो नमो रुद्राय क्षेत्राणां पतये नमो नमः सूताय हञ्जाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारुवस्वधाय औषधीनां पतये नमो नमो चैर्घोषाय क्रन्दय देवतेनां पतये नमो नमः कृत्स्नवीताय धावते सत्परां पतये नमः नमः सहमानाय निर्व्याधनाव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने तेनानां पतये नमो नमो निषङ्गिने तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाविभ्यो युगागं तद्भ्यो मुष्टकां पतये नमो नमः सिमद्भ्यो नक्तञ्चरभ्यः प्रवृन्तानां पतये नमो नमः स्नेशने गिरिचराय कुलञ्चानां पतये नमो नमः शमद्भ्यो धन्वाभ्यश्च वो नमो नमः धन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सजेभ्यश्च वो नमो नमः स्यद्भ्यो विद्येभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सुभद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो यज्ञन्तेभ्यश्च वो नमो नमः वनाभ्यस्त्रिमहतेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः ग्रहेभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यष्टेभ्यो निषादेभ्यश्च वो नमो नमः धन्वगद्भ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च वशपतये च नमो नीलग्रीवाय च जगन्धाय च नमः कवर्दिने च युक्तकेशाय च नमः साक्षाय च शतधन्वने च नमो गिरिशाय च सुप्रविष्टाय च नमो मेघष्टमाय च शमते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आधुरोपाधुराय च नमः शीघ्र्याय च शीभ्याय च नमो ऊर्व्याय च वस्वन्याय च नमः शोधस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च विकल्पाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिशय्याय च नमो याम्याय च क्षेम्याय च नमो वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च अश्वथाय च नमः शूराय च वभिन्दते च नमो वर्णिने च रोथिने च नमो बल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय च अनन्याय च नमो विष्णवे च प्रमुषाय च नमो देवताय च प्रहिताय च नमो निषङ्गिने च श्रीमते च नमस्ते कृष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च कट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे विधाय च दूरे विधाय च नमो से च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च लाड्याय च नमः षष्ट्याय च प्रेम्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च वरेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो रोप्याय च लप्याय च नमः ऊर्म्याय च सौम्याय च नमः पर्ण्याय च वर्णशद्याय च नमः पगरमाणाय च विघ्नते च नमः आखिलते च प्रखिलते च नमः वाक्यदिकेभ्यो देवानागुं हृदयेभ्यो नमः विक्षीणकेभ्यो नमः चिन्वत्केभ्यो नमः निर्हतेभ्यो नमः मेवत्केभ्यः द्रापे अन्धस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां माधेर्मारोमो येषां किञ्चनामतो या ते रुद्रशिवातनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्तिने क्षेद्वीराय प्रभरामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातरं मृडानो रुद्रोदनो मे स्कृतिक्षेद्वीराय नमसा विधेमते यच्छन्तयो शमनराय जे पिता तदस्यामतरुद्रप्रणीतौ मानो महान्तपतमानो भगमानोक्षन्तपतमानोक्षितम् मानो वधेः पितरं मोदमातरं प्रियामानस्तनमो रुद्रैरिषः मानस्तोकेतनये मान आयुषि मानो घोषमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नौ तपोरुषघ्ने क्षयद्वीरायुषं नमस्मेते अस्तु रक्षाचनोऽधिजदेव प्रोह्यदातनः शर्म यच्छद्विबर्हाः स्वहिष्ठुदङ्गत्तसदैवानं मृगन्नभेमोपहत्नमुग्रम् मृडाचरित्रे रुद्रस्तवानोऽन्यन्ते अस्मन्निव बन्तु सेनाः परिणो रुद्रस्य हेतो वृणत्वभूद्वेषस्य धर्मतिलघायोः अवस्थिरामगवद्भस्तनः शमेढ्वस्तोकायतनयाय नृडया मेभष्टमशुवतमशुवो नः समना भव परमे वृक्षायुधं निदाय कृत्तिं वसानाचरपिनाकं बिभ्रदागहि विजयदविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रवं हेदयोऽन्यमस्मन्युपङ्कुताः सहस्राणि सहस्रधा बाहुवस्तव हेदयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषां सहस्रयोजने वधन्वानि तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रेवाश्रुतिगण्ठाः शर्वाधाक्षमाचराः नीलग्रेवाश्रुतिगण्ठादिभवं रुद्रापश्चिताः ये वृक्षेषु पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्दिनः येऽन्येषु विद्यन्ति पात्रेषु पतो जनान् ये पथाम्पतिरक्षैलवृदायव्युधः ये तीर्थानि प्रचलन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुन्तश्च दिशो रुद्राविजस्थिरे तेषागुन्तस्त्रयोजने विधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो दश प्राचे दश दक्षिणा दश पदे चेत् दशोदे चेत् दशोद्वास्तेभ्यो नमस्ते नामृडयन्तु ते यन्दिष्मो यश्च नो द्वेष्टितं वोतुम्भे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्धनान् मृत्योर्मुक्षीयमामृतात् अपमृत् रुद्रोऽग्नौ योऽप्सयोषधीशयो रुद्रो विश्वाभुवनाय वेशतस्मै रुद्राय नमोऽस्तु तमुष्टिः यस्विषस्सु धन्वायो विश्वस्य क्षेत्रभेद्यस्य इक्ष्वामहेशो मनसाय रुद्रन्नमोऽभिर्देववसुरेन्दुवस्य
अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमनिषदः एते सहस्रमैदं पाशाकृत्वावर्त्याय हन्तते तान् यज्ञस्य मायया सर्वानवयोजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अग्ना विष्णोऽथ जोषसे मा वर्धन्तु वाङ्गिरः द्युम्नेर्वाजेभिरागतम् वाजश्च मे प्रथमश्च मे प्रयदिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कदश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे ज्योतिश्च मे सुनश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च माधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे पदञ्च महोदश्च मे सहश्च मे आयुश्च मे जराच मे आत्मा च मे तनोश्च मे धर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे पुरोगं च मे शरीराणि च मे ज्येष्ठ्यं च माधिपत्यं च मे वन्यश्च मे भामश्च मे मश्च मे भ्रश्च मे जयवा च मे महिमा च मे वरिमा च मे पृथिवा च मे वर्ष्मा च मे द्राभुवा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वचश्च मे त्वचिश्च मे क्रीडा च मे बोधश्च मे क्षमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे शंत मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे यन्ताच मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे देवादश्च मे दीर्घायुष्यञ्च मे नमित्रञ्च मे भयञ्च मे शिवञ्च मे शयनञ्च मे शोषा च मे सुधिरञ्च मे ऊर्च मे सोनृदाच मे पयश्च मे रजश्च मे घृतञ्च मे वधुच मे दग्धिश्च मे जभेदश्च मे गजश्च मे वृष्टिश्च मे औभ्यज्यञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे उपृच्च मे बृहश्च मे यवाश्च मे मासाश्च मे दिलाश्च मे मुद्गाश्च मे घल्वाश्च मे गोधूवाश्च मे मुसलाश्च मे प्रियङ्गलश्च मे नभश्च मे श्यामाकाश्च मे निवाराश्च मे अस्मात् मे मृत्तिकाच मे गरेश्च मे पर्वताश्च मे दिगदाश्च मे वनस्पतिश्च मे रण्यञ्च मे यश्च मे शेषञ्च मे त्रिभुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मापश्च मे विरुधश्च मोषधयश्च मे कृष्णपत्यञ्च मे कृष्णपत्यञ्च मे भूतिश्च मे वधुश्च मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्थश्च मे यमश्च मे यदिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे शिरो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मपांश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थूपमाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे रुद्रश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे महेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भौष्णश्च मे वाग्देवतश्च मे आर्योजनश्च मे इन्द्रश्च मे बर्हिश्च मे वेदश्च मे विष्णुयाश्च मे चलश्च मे तमसाश्च मे ग्रावाणश्च मे सर्वश्च मे पर्वाश्च मे दिशवलेश्च मे द्रोणकलशश्च मे वायुव्याश्च मे भूपतिश्च मे आधवनीयश्च मे अग्निर्भ्यश्च मे हरिर्भानश्च मे रुद्रश्च मे रुद्रश्च मे प्रोडाश्च मे पदताश्च मे वरुणश्च मे सदाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे दश्च मे पृथिवीश्च मे दितिश्च मे दितिश्च मे द्यौश्च मे करेरङ्गयोधिश्च मे यज्ञेन कल्पन्तामृत मे सामत मे स्तोमश्च मे यजुश्च मे दीक्षा च मे यतश्च मे ऋतश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्यापुराद्रतन्तरे च मे यज्ञेन कल्पेताम् गन्धाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवीच मे दित्यवाच्च मे दित्यौहिच मे पञ्चाविश्च मे पञ्चावीच मे त्रिवत्सश्च मे त्रिवत्साच मे तुर्यवाच्च मे तुर्योहिच मे पष्ठवाच्च मे पष्ठौहिच मोक्षाच मे वशाच वर्षभश्च मे
वेहच्चमे नद्वाच्चमे धेनुश्चमायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एकादशमे तिस्रष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतितमे त्रयोविंशतितमे पञ्चविंशतितमे सप्तविंशतितमे नवविंशतितमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतुस्रष्टमे चतुर्दशतमे द्वादशतमे षोडशतमे विंशतितमे चतुर्विंशतितमे अष्टाविंशतितमे द्वात्रिंशत्तमे षट्त्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे द्वादशसप्तशश्च त्रिदशचतुष्टशश्च ऊर्ध्वश्च शान्त्यायश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनिर्यज्ञनिर्बृहस्पतिरुत्थामदानि सगुंसद्विश्वे देवासो मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदेन देवेभ्यो वाचमुद्योगं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अदन्तु शोभाये पितरो नमदन्तु ओम शांति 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 सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् तभूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुषयो वेदकं सर्वं यद्भूतं यच्च भव्यम् उपामृतत्वस्येषाणः यदन्येनातिरोहति एतावानस्य महिमा अथो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्धोदयपुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं विक्रामत् शासनानुशनेऽभि तस्मात् विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्मैश्रद्धविः सप्तास्यादन्वरिधयः सप्तदमिदः कृताः देवायज्ञं तन्वानाः अबद्धं पुरुषं पशुं तञ्यज्ञं बहिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवायन्ता साध्या ऋषयश्च ये तस्माज्जज्ञात् सर्वभूतः पशोगस्तागश्चक्रे वायुव्यान् अरण्यान् ग्राम्याश्च ये तस्माज्जज्ञात् सर्वभूतः तस्मान्जज्ञे छन्दागुं जज्ञे तस्मात् जायन्त एके चोपयातः गावो जज्ञे तस्माज्जाता अजावयः यत्पुरुषं जगतो कदिधाव्यकल्पयन् मुखं किमस्य को बाहो का उरूपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्षोद्योत्सववर्तता पद्भ्यां भवदुःश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनिवदास्ते धाता परस्ताद्यमुदाजहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वाननुपे भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमेजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्य दन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च
विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमुदयः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यालपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मणं जनयन्तः देवाग्रे ब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवासन्मते श्रेष्ठते लक्ष्मीश्च पत्यो अहोरात्रे पार्श्वे नक्षत्राय रूपम् अश्विनो व्याप्तम् इष्टं मनिशाना अमुं मनिशाना सर्वं मनिशाना तच्छंयो रावृणीमहे गादयज्ञाय गादयज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वजिगातु भेषजम् यज्ञास्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वन्नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदं विश्वस्यात्मेश्वरगुं शाश्वतगुं शुभमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तन्नारायणः परः नारायणपरो ज्योताध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रदेगाजगुं हृदयं चाप्यधोमुखम् अतो निश्चाविदस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाते विश्वस्यायतनं महतो सन्ततं शिलाभिस्तुलम्बत्याघोषसन्निभं तस्यान्ते सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानन्यर्विश्वाच्चर्विश्वतोमुखः स्वगृहतिष्ठन्नाहारमधुरः कविः तिर्यगोर्धमदश्चायैरस्मयस्तस्य सन्तता सन्तापयति सन्देहमापादनमस्तकः तस्य मध्ये वह्निशिखायोद्धा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा निवारशोकवत्तन्वे पीताभास्वत्यरूपमा तस्याः मध्ये परमात्मा व्यवस्थितः स ब्रह्म शिवः सहस्रेन्द्रस्वोक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलं तपति तद्रुचा मण्डलगुं सरुचा लोकोऽथय एष एतस्मिन् मण्डले चिद्दीप्यते तानि सामानि साम्ना लोकोऽथय एष एतस्मिन् मण्डले चिपुरुषस्थाने योगं सयैषा मण्डलगुं सयैषा लोकस्यैषा त्रय्येन विद्यातपति एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेजो जो बलं यशश्चक्षुश्रोत्रमात्मा मनोमन्युर्मनुर्मृत्युः सत्यो मित्रो वायुराकाशः प्राणो लोकपालः कः किङ्कान्तत् सत्यमन्नममृतो जीवो विश्वः कथमस्वयंभुः ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर् ब्रह्मणः सायुज्यगुं सलोकतामाप्नोत्येतासामेव देवतानागुं सायुज्यगुं साष्टितागुं समानलोकतामाप्नोति य एवं वेदेत्युपनिषत् निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः
परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनोरणाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वघोरेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये उमापतये पशुपतये नमो नमः ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु कद्रुद्राय प्रचेदसे मेढुष्टमाय दव्यसे वोजेमशन्तमं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वैकङ्कत्यग्निहोत्र हवने भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 अभोगेभ्यो यततो न ओ नमाप्यायय हरिवो वर्धमाना यदा स्तोत्रभ्यो मयि गोत्रारुदासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावाशिष्मतन्नो मासीत् ॐ शान्तिः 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 हरिः ओम श्री शंकराचार्यवर्याय नमः। शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ओम श्री शंकराचार्यवर्याय नमः।
ब्रह्मानन्दप्रदायकाय नमः अज्ञानतिमिरादित्याय नमः सुज्ञानाम्बुधिचन्द्रमसे नमः वर्णाश्रमप्रतिष्ठात्रे नमः श्रीमते नमः मुक्तिप्रदायकाय नमः शिष्योपदेशनिरताय नमः भक्ताभीष्टप्रदायकाय नमः सूक्ष्मतत्त्वरहस्यज्ञाय नमः कार्याकार्यप्रबोधकाय नमः ज्ञानमुद्राञ्चितकराय नमः शिष्यहृत्तापहारकाय नमः परिव्राजश्रमोधर्त्रे नमः सर्वतन्त्रस्वतन्त्रधिये नमः अद्वैतस्थापनाचार्याय नमः साक्षाच्छङ्कररूपधृते नमः षण्मतस्थापनाचार्याय नमः त्रयीमार्गप्रकाशकाय नमः वेदवेदान्ततत्त्वज्ञाय नमः दुर्वादिमतखण्डनाय नमः वैराग्यनिरताय नमः शान्ताय नमः संसारार्णवतारकाय नमः प्रसन्नवदनाम्भोजाय नमः परमार्थप्रकाशकाय नमः पुराणस्मृतिसारज्ञाय नमः नित्यतृप्ताय नमः महते नमः शुचये नमः नित्यानन्दाय नमः निरातङ्काय नमः निस्सङ्गाय नमः निर्मलात्मकाय नमः निर्ममाय नमः निरहङ्काराय नमः विश्ववन्द्यपदाम्भुजाय नमः सत्त्वप्रधानाय नमः सद्भावाय नमः सङ्ख्यातीतगुणोज्ज्वलाय नमः अनघाय नमः सारहृदयाय नमः सुधिये नमः सारस्वतपदाय नमः सत्यात्मने नमः पुण्यशीलाय नमः सांख्ययोगविचक्षणाय नमः तपोराशये नमः महातेजसे नमः गुणत्रयविभागविदे नमः कलिघ्नाय नमः कालकर्मज्ञाय नमः तमोगुणनिवारकाय नमः भगवते नमः भारतीजयत्रे नमः शारदाह्वानपण्डिताय नमः धर्माधर्मविभागज्ञाय नमः लक्ष्यभेदप्रदर्शकाय नमः नादबिन्दुकलाभिज्ञाय नमः योगिहृत्मद्मभास्कराय नमः नित्यानित्यविवेकवते नमः चिदानन्दाय नमः चिन्मयात्मने नमः परकायप्रवेशकृते नमः अमानुषचरित्राढ्याय नमः क्षेमदायिने नमः क्षमाकराय नमः भव्याय नमः भूरिमहिम्ने नमः विश्वरञ्जकाय नमः स्वप्रकाशाय नमः सदाधाराय नमः विश्वबन्धवे नमः कैलासयात्रसम्प्राप्तचन्द्रमौळिप्रपूजकाय नमः काच्यां श्रीचक्रराजाख्यन्त्रस्थापनदीक्षिताय नमः श्रीचक्रात्मतकाटङ्कतोषिताम्बामनोरथाय नमः श्रीब्रह्मसूत्रोपनिषद्वाह्यादिकण्ठकल्पकाय नमः ॐ चतुष्षष्टि अत्रे नमः ॐ महामतये नमः ॐ द्विसप्ततिमोच्छेत्रे नमः ॐ सर्वदिग्विजयप्रभवे नमः ॐ काषाय वसनोपेताय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ ज्ञानात्मकैकदण्डाढ्याय नमः ॐ कमण्डलुलसत्कराय नमः ॐ गुरुभूमण्डलाचार्याय नमः ॐ भगवत्पादसंज्ञकाय नमः ॐ व्याससन्दर्शनप्रीताय नमः ॐ स्वराय नमः ॐ सौन्दर्यलहरी मुख्यबहुस्तोत्रविधायकाय नमः ॐ चतुष्षष्टिकलाभिज्ञाय नमः ॐ ब्रह्मराक्षसमोक्षदाय नमः ॐ श्रीमन्मण्डनमिश्राख्यस्वयम्भूजयसन्नुताय नमः ॐ तोटकाचार्यसम्पूज्याय नमः ॐ पद्मपादार्जिताङ्घ्रिकाय नमः ॐ हस्तामलकयोगेन्द्रब्रह्मज्ञानप्रदायकाय नमः ॐ सुरेश्वराख्यसत्यस्थसन्न्यासाश्रमदायकाय नमः ॐ नृसिंहभक्ताय नमः ॐ सद्रत्नहेरम्बपूजकाय नमः ॐ व्याख्यानसिंहासनाधीशाय नमः ॐ जगत्पूज्याय नमः ॐ जगद्गुरवे नमः ॐ श्रीमच्छङ्करभगवत्पादाचार्यस्वामिने नमः ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ फालनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ शिखिवाहनाय नमः ॐ दुषड्भुजाय नमः
ఓం దిషణ్ణాత్రయాయ నమః ఓం శక్తిధరాయ నమః ఓం పిశితాశప్రభంజనాయ నమః ఓం తారకాసురసంహర్త్రే నమః ఓం రక్షోబలవిముదర్శనాయ నమః ఓం మత్తాయ నమః ఓం ప్రమత్తాయ నమః ఓం ఉన్మత్తాయ నమః ఓం సురసైన్యసురక్షకాయ నమః ఓం దేవసేనాపతయే నమః ఓం ప్రాజ్ఞాయ నమః ఓం కృపాలవే నమః ఓం భక్తవత్సలాయ నమః ఓం ఉమాసుతాయ నమః ఓం శక్తిధరాయ నమః ఓం కుమారాయ నమః ఓం క్రౌంచధారణాయ నమః ఓం సేనానియే నమః ఓం అగ్నిజన్మనే నమః ఓం విశాఖాయ నమః ఓం శంకరాత్మజాయ నమః ఓం శివస్వామినే నమః ఓం గణస్వామినే నమః ఓం సర్వస్వామినే నమః ఓం సనాతనాయ నమః ఓం అనంతశక్తయే నమః ఓం అక్షోభ్యాయ నమః ఓం పార్వతీప్రియనందనాయ నమః ఓం గంగాసుతాయ నమః ఓం శరోద్భవాయ నమః ఓం ఆహూతాయ నమః ఓం పావకాత్మజాయ నమః ఓం జృంభాయ నమః ఓం ప్రజృంభాయ నమః ఓం ఉజృంభాయ నమః ఓం కమలాసనసంస్థితాయ నమః ఓం ఏకవర్ణాయ నమః ఓం ద్వివర్ణాయ నమః ఓం త్రివర్ణాయ నమః ఓం సుమనోహరాయ నమః ఓం చతుర్వర్ణాయ నమః ఓం పంచవర్ణాయ నమః ఓం ప్రజాపతయే నమః ఓం మహత్పతయే నమః ఓం అగ్నిగర్భాయ నమః ఓం శమేగర్భాయ నమః ఓం విశ్వరేతసే నమః ఓం సురారిఘ్నే నమః ఓం హరిద్వర్ణాయ నమః ఓం శుభకరాయ నమః ఓం వసుపతే నమః ఓం వటువేషభృతే నమః ఓం పూష్ణే నమః ఓం గభస్తయే నమః ఓం గహనాయ నమః ఓం చంద్రవర్ణాయ నమః ఓం కళాధరాయ నమః ఓం మాయాధరాయ నమః ఓం మహామాయనే నమః ఓం కైవల్యాయ నమః ఓం సహాత్మకాయ నమః ఓం విశ్వయోనయే నమః ఓం అమేయాత్మనే నమః ఓం తేజోనిధయే నమః ఓం అనామయాయ నమః ఓం పరమేష్ఠినే నమః ఓం పరబ్రహ్మణే నమః ఓం పులిందకన్యభృత్రే నమః ఓం మహాసారస్వతప్రదాయ నమః ఓం ఆశ్రితాఖిలధార్త్రే నమః ఓం చోరఘ్నాయ నమః ఓం రోగనాశనాయ నమః ఓం అనంతమూర్తయే నమః ఓం ఆనందాయ నమః ఓం కృతనాయ నమః ఓం డంబాయ నమః ఓం పరమడంబాయ నమః ఓం మహాడంబాయ నమః ఓం వృషాకపయే నమః ఓం కారణోత్పత్తమేహాయ నమః ఓం కారణాతీత విగ్రహాయ నమః ఓం అనీశ్వరాయ నమః ఓం అమృతాయ నమః ఓం ప్రాణాయ నమః ఓం ప్రాణాయామపరాయణాయ నమః ఓం విరుద్ధహంత్రే నమః ఓం వీరఘ్నాయ నమః ఓం రక్తశ్యామగళాయ నమః ఓం శ్యామకంధరాయ నమః ఓం మహతే నమః ఓం సుబ్రహ్మణ్యాయ నమః ఓం గహప్రీతాయ నమః ఓం బ్రహ్మణ్యాయ నమః ఓం బ్రాహ్మణప్రియాయ నమః ఓం వేదవేద్యాయ నమః ఓం అక్షయఫలప్రదాయ నమః ఓం శ్రీవల్లీ దేవసేన సమేత శ్రీ సుబ్రహ్మణ్యస్వామినే నమః यत्पुरुषं विदधुः कथाव्यकल्पयन् मुखं किमस्य गौ बाहो का ऊरु पादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत
సభాయై నమః. అజ్ఞానాం జాహ్నవీతీర్థం విద్యాతీర్థం వివేకినాం సర్వేషాం సుఖదం తీర్థం భారతీతీర్థమాశ్రయే. విద్యా వినయ సంపన్నం వీతరాగం వివేకినం వందే వేదాంతతత్వజ్ఞం విధుశేఖర భారతీం. జగద్గురుచరణారవిందాభ్యాం నమః. జగద్గురువులు శ్రీ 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 అనంత విభూషితులు శృంగేరి జగద్గురువులు శ్రీమద్భారతీ తీర్థ మహాస్వామి వారి పంచసప్తతితమ అనగా 75 సంవత్సరాల వర్ధంతి మహోత్సవంలో భాగంగా ఈ సంవత్సరమంతా కూడా చాలా విశేషమైనటువంటి కార్యక్రమాలు జరిగాయి. దానిలో భాగంగా జగద్గురువుల ఆజ్ఞానుసారం లోక కళ్యాణార్థం చేసినటువంటి సకల కార్యాలు అందరికీ సిద్ధించి సకల జనాలు సుఖశాంతులతో ఉండడానికి సనాతన ధర్మం పరిఢవిల్లడానికి జగద్గురువుల అనుగ్రహం మనందరికీ దోహదపడుతుంది. అలాంటి విశేషమైనటువంటి ఈ రోజున మనం చేసుకున్నటువంటి ఆదిత్యాది నవగ్రహ పురస్సర ఆయుష్యహోమం, గురువుల యొక్క పాదపూజా మహోత్సవం ఇవన్నీ కూడా సఫలీకృతంగా సకల జనావళికి కూడా ఫలాలు అందించడానికి సుఖశాంతులతో ఉండడానికి లోక కళ్యాణార్థం ఉండడానికి చేసినటువంటి కార్యక్రమంలో భాగంగా గురువువారి అనుగ్రహంతో జగద్గురువుల ఆశీస్సులతో ఈరోజు మన సుందరంగా కళ్యాణ మంటప భవన నిర్మాణం చేయుటకు శ్రీకారం చుట్టడం జరిగింది. అందుకని అందరూ కూడా పత్రం పుష్పం ఫలంతోయం యోమే భక్త్యా ప్రయచ్చతి అని గీతలో భగవానుడు చెప్పినట్టుగా మనందరికీ కూడా ఉపయోగపడేటువంటి ఆ కళ్యాణ మంటపానికి, సుందర భవన నిర్మాణ కళ్యాణ మంటపానికి మనవంతుగా అమ్మవారికి చక్కటి సంకల్పం చేసుకొని మన కార్యక్రమాలన్నీ కూడా నిర్విఘ్నంగా జరగడానికి ఆ జగద్గురువులని నిరంతరం ప్రార్థిస్తూ ఉందాం. భారతీ కరుణాపాత్రం భారతీ పదభూషణం భారతీ పదమారూఢం భారతీ తీర్థమాశ్రయే. జగద్గురుచరణారవిందాభ్యాం నమః. ఓం సోమో వా ఏతస్య రాజ్యమాదత్తే యో రాజాసన్ రాజ్యో వా సోమేన యజతే దేవసువామేతాని హవీగుంసి భవంతి ఏతావంతో వై దేవానాగుం సవాః తయేవాస్మై సవాన్ ప్రయచ్చంతి తయేనం పునః సువంతే రాజ్యాయ దేవసో రాజా భవతి. प्रथमं पुरस्तात् विश्वादयो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानकुं सनो देवशुभया स्मृत्या संयुनक्तो यस्मात् परन्ना परमस्ति किञ्चिद्यस्मान्नानि यो न ज्यायो अस्ति कश्चित् वृक्षैव स्तब्धो दिवितिष्ठत्येकस्तेनेरम्भु पुरुषेण सर्वं न कर्मणा न प्रजया धनेन त्यागेनैके अनुदत्तमानशुः परेण गण्यहितं गुहायां बिभ्राजने दध्यतयो विशन्ति वेदान्तविज्ञानसनिश्चितार्था सन्न्यासयोगाच्युतयः शुद्धसत्त्वा ते ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे वक्रं विभावं परमेश्वरोदयं यत्पुण्डरीकं परमध्यसर्गस्थं तत्राभिरस्त्रं गगनं विशोकस्तस्मिन् यदन्तस्तुपासितव्यम् यो वेदादोऽसरप्रोक्तो वेदान्ते च प्रतिष्ठिता तस्य प्रकृतिरीनस्य यः परः स महेश्वरः स्नानाञ्जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां
सर्वेषां सुखदं तीर्थं भारते तीर्थमाश्रये करुणापात्रं भारते पदभूषणं भारते पदमारूढं भारते तीर्थमाश्रये जय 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 మన మఠంలో ఒక సాంప్రదాయం ఉంది, అందరూ ఉంటారని నానుడి ఉంది. అందుకని ప్రసాదం తీసుకునేప్పుడు మాత్రం ఎవరు తొందరపడరు. ఆ నానుడి ఉంది. ముందుగా ఆడవాళ్ళని పంపించి లైన్లోకి జాగ్రత్తగా మగవాళ్ళు వచ్చి ఉడుదుడుకులు అలసటలు లేకుండా అందరూ గురువుల అనుగ్రహాన్ని నిరంతరం వారి అనుష్ఠాన బలాన్ని తపోబలాన్ని మనందరికై దారపోస్తున్నటువంటి లోక కళ్యాణార్థం జగద్గురువుడు చేసేటువంటి చక్కటి ఈ కార్యక్రమంలో అందరూ పాలుపంచుకొని ప్రసాదాలు తీసుకొని స్వామివారి కృపకు పాత్రులు కాగలరు. ఓం శ్రీమత్ పరమహంస పరివ్రాజకాచార్య వర్యా ప్రవాక్య ప్రమాణ పారాపారపారేణ రమణీయమాస ప్రాణాయామ ప్రత్యాహార ధారణా ధ్యాన సమాధ్యష్టాంగ యోగానుష్ఠాన నిష్ఠా తపశ్చక్రవర్తి అనాద్య విచ్ఛిన్న శ్రీ శంకరాచార్య గురు పరంపరా ప్రాప్త సదర్శన స్థాపనాచార్య వ్యాఖ్యాన సింహాసనాధీశ్వర సకల నిగమాగమ సార హృదయ సాంఖ్యత్రయ ప్రతిపాదక వైదిక మార్గ ప్రవర్తక సర్వతంత్ర స్వతంత్ర ఆది రాజధాని విద్యానగర మహారాజధాని కర్ణాటక సింహాసన ప్రతిష్టాపనాచార్య శ్రీమద్ రాజాధిరాజ గురు భూమండలాచార్య ఋష్యశృంగ పర్వరాధేశ్వర తుంగభద్రాధీరవాసి శ్రీమద్ విద్యాశంకర పాద పద్మారాధక శ్రీమద్ జగద్గురు శ్రీమద్ అభినవ విద్యాతీర్థ మహాస్వామి గురు కమల సంజాత శ్రీమద్ జగద్గురు శ్రీ భారతీతీర్థ మహాస్వామినాం తత్హృదయోః సాష్టాంగ ప్రణామాన్ సమర్పయామః. భక్తులకు మనవి, దయచేసి ఒక సింగిల్ లైన్లో రండి. మీ ఆభరణాలు, మణి పర్సులు మరియు మొబైల్ ఫోన్స్ ఇవన్నీ చాలా జాగ్రత్తగా చూసుకోవాల్సిందిగా కోరుకుంటున్నాము. మరి ప్రసాదం తీసుకున్నాక దయచేసి కింద కళ్యాణ మండపంలో కింద భోజన సదుపాయం చేయబడింది కాబట్టి భోజన ప్రసాదాన్ని కూడా స్వీకరించి వెళ్ళాల్సిందిగా మనం కోరుకుంటున్నాము. ఒకే లైన్లో రండి, దయచేసి సింగిల్ లైన్లో రండి. శ్రీనివాస్ సింగిల్ లైన్లో పంపు. అది మనకి భాగ్యనగరంలో ఈ స్థలాన్ని మన పీఠానికి సమర్పించినటువంటి వారు నింబేల్కర్ గారి కుటుంబము. వారు భాగ్యనగరంలో ఈ నడిబొట్టున ఈ స్థలాన్ని పీఠానికి సమర్పించారు వారి కుటుంబ సభ్యులు. అలాంటి విశేషమైనటువంటి క్రతువు చేయకపోతే మనందరికీ అమ్మవారిని, అయ్యవారిని, స్వామివారిని కొలుచుకునే ఆ భాగ్యం మనకి ఇక్కడ కలిగేది భాగ్యనగరంలో. అలాంటిది విశేషమైనటువంటి ఈ స్థానాన్ని వారు నింబేల్కర్ గారి కుటుంబం పీఠానికి సమర్పించింది. సురరి పుజారా